लिब्रे आफीस् क्याल्क् मध्ये चित्रयोजकबोधकप्रशिक्षणं प्रति स्वागतम्। अस्मिन् प्रशिक्षणे वयं लेखेषु चित्रसञ्चिकां योजयितुम् अभ्यसामः। उदाहरणार्थं जेपेग, पीएनजी अथवा बीएमपी। अत्र वयम् उबुन्तु लिनक्स इत्यस्य 1004 तमम् आवृत्तिं, लिब्रे आफीस् सूट् इत्यस्य 334 तमम् आवृत्तिं च उपयुञ्जामहे। स्प्रेड्शीट् मध्ये क्लिप्बोर्ड् साहाय्यात् ग्राफिक् प्रोग्राम् द्वारा अथवा गैलरी द्वारा वा चित्राणि योजयितुं शक्यन्ते। अस्मिन् विषये किञ्चित् जानीमः। पर्सनल फाइनान्स trackerओड्स् स्प्रेड्शीट् उद्घाटयामः। प्रथमं शीत् 2 चिन्वन्तु। अस्य पत्रस्य कृते चित्राणि योजयामः। एकं कोशं चित्वा अनन्तरं चित्राणां योजनं वरम्। भवतां गणकयन्त्रे यदि इदानीमेव चित्राणि सन्ति तर्हि इन्सर्ट् विकल्पं नुत्त्वा पत्रं प्रति चित्राणि योजयितुं शक्यन्ते। अनन्तरं पिक्चर विकल्पं चित्वा फ्रॉम् फिले विकल्पं चिन्वन्तु। यत्र भवन्तः चित्रं योजयितुमिच्छन्ति तत् स्थानं चिन्वन्तु। डेस्कटॉप मध्ये इमेजेस् सञ्चये कानिचन चित्राणि सङ्गृहीतानि सन्ति। तत्र इमेज 1 चिनुमः। लोकेशन क्षेत्रे चित्रस्य नाम प्रदर्शितमस्ति। ओपेन कीलं नुदन्तु। स्प्रेड्शीट् मध्ये चित्रं प्रदर्शितमस्ति। अस्य लिंक् करणद्वारा अपरं चित्रं योजयामः। आदौ कोशमेकं चिनुमः। इन्सर्ट् पिक्चर एतद्वयं नुदामः। तत्र फ्रॉम् फिले मध्ये अपरं चित्रं चिनुमः। इमेज 2 नुदन्तु। चित्रं लेखेन सह लिंक् कर्तुं लिंक विकल्पं चिन्वन्तु। किञ्च ओपेन विकल्पं नुदन्तु। दृश्यमानायां संवादपेटिकायां कीप लिंक कीलकं नुदन्तु। इदानीं चित्रं सञ्चिकया सह लिंक् जातमस्ति। लिंकिंग। वयं यदा सञ्चिकां क्लिक् कुर्मः तदा प्रथमतया इदं यदा सञ्चिका रक्षिता भवति तदा स्प्रेड्शीट् इत्यस्य गात्रं न्यूनीकरोति। अत्र अस्माकं स्प्रेड्शीट् न किमपि चित्रं धरति। द्वितीयतया इदम् उपयोक्तुः सञ्चिकाद्वयमपि प्रत्येकतया परिवर्तितुम् अवकाशं प्रदास्यति। चित्रसञ्चिकायां कृतानि सर्वाणि परिवर्तनानि स्प्रेड्शीट् मध्ये यत् चित्रं लिंक् जातं वर्तते तस्मै अन्वेति। सञ्चिकया सह यत् इमेज 2 लिंक् जातमस्ति तद्वयं भस्मवर्णं प्रति परिवर्तयामः। चित्रेऽस्मिन् परिवर्तनानि आनेतुं गिम्प इति चित्रपरिवर्तकम् उपयुञ्जामहे, अथवा भवन्तः निजगणकयन्त्रे विद्यमानस्य यस्य कस्यापि परिवर्तकस्य उपयोगं कुर्वन्तु। आदौ पर्सनल फाइनान्स trackerओड्स् रक्षित्वा पिदधातु। अनन्तरं चित्रलेखम् उद्घाटयन्तु। इमेज 2 चिन्वन्तु। इदानीं माउस इत्यस्य दक्षिणकीलं नुत्त्वा ओपेन विथ गिम्प चिन्वन्तु। गिम्प मध्ये इमेज 2 उद्घटति। चित्रं ग्रेस्केल प्रति परिवर्तयामः। इदानीं चित्रं रक्षित्वा पिदधतु। पर्सनल फाइनान्स trackerओड्स् उद्घाटयन्तु। इमेज 2 इदानीं भस्मवर्णे दृश्यते। परं सञ्चिकानां लिंक् करणस्य प्रमुखा समस्या नाम यदा भवन्तः स्प्रेड्शीट् इत्येतत् अन्यगणकयन्त्रम् उपयोक्तारं वा प्रति प्रेषयन्ति तदा स्प्रेड्शीट् चित्रसञ्चिका एतद्द्वयमपि प्रेषणीयं भवति। अर्थात् भवद्भिः सञ्चिकाद्वयमपि कुत्र सङ्गृहीतमिति स्मरणे स्थापनीयं भवति। स्प्रेड्शीट् इत्यस्य दक्षिणपार्श्वं प्रति चित्रमिदं नयामः। चित्राणां योजनाय अपरं विधानं नाम चित्रसङ्ग्रहणसञ्चयतः साक्षात् चित्रम् आकृष्य स्प्रेड्शीट् मध्ये त्यक्तव्यम्। इदानीं तथैव चित्रम् आकृष्य स्प्रेड्शीट् मध्ये त्यजामः। चित्रसञ्चिकाम् आकृष्य स्प्रेड्शीट् मध्ये अभीष्टस्थाने त्यजन्तु। लेखं प्रति चित्रं योजितमस्ति। Ctrl Z कीलकद्वयं नुत्त्वा प्राग्वत् कुर्मः। आकर्षणत्यागविधानेन लिंक् कुर्मः। सुलभमिदम्। चित्रस्य आकर्षणकाले Ctrl Shift इति कीलकद्वयं समानकाले गृह्णन्तु। इदानीं चित्रसञ्चिका अस्मदीयसञ्चिकायां लिंक् कृतं वर्तते। Ctrl S कीलकद्वयस्य समानकाले नोदनद्वारा क्याल्क् सञ्चिकां रक्षामः। सञ्चिकां पिदधतु।
इदानीं चित्रसङ्ग्रहसञ्चयं प्रति गच्छामः। अस्माभिः योजितसञ्चिकायाः image3.jpg इत्यस्याः कृते image4.jpg इति नामान्तरं दद्मः। पर्सनल फाइनान्स trackerओड्स् सञ्चिकां पुनरुद्घाटयामः। लिंक कृतं चित्रमिदानीं न दृश्यते। लिंक लेखः दोषदूषितत्वं प्रदर्शयन् अस्ति। इदं लिंक नाशयन्तु। प्रशिक्षणमिदं स्वल्पकालं प्रति स्थगयित्वा निर्दिष्टकार्यं कुर्वन्तु। कैल्क शीट् मध्ये चित्रमेकं लिंक कृत्वा रक्षित्वा पिदधतु। इदानीं यत्र चित्रं सङ्गृहीतमस्ति तत् सञ्चयं गत्वा तद् नाशयन्तु। कैल्क सञ्चिकाम् उद्घाट्य चित्रं दृश्यते न वा इति परीक्षन्तु। चित्रसञ्चिकायां पुनः चित्रं पेस्ट् कुर्वन्तु। कैल्क सञ्चिकायां चित्रं दृश्यते न वा इति परीक्षन्तु। स्टैण्डर्ड् टूलबार इत्यस्य अधः नूतनं टूलबार पश्यन्तु। अस्मै पिक्चर इति नाम। पिक्चर टूलबार इत्यस्य उपरिष्टात् वामपार्श्वे विद्यमानः फिल्टर इति विकल्पः चित्रपरिवर्तनसाधकविकल्पान् अस्मभ्यं ददाति। Ctrl Z कीलकद्वयं नुत्वा प्राग्वत् कुर्मः। ग्राफिक्स मोडे कीलकं चित्रं भस्मवर्णं प्रति शुक्लकृष्णमिश्रितवर्णं प्रति वाटरमार्क प्रति च परिवर्तयितुं विद्यमानान् साहाय्यकविकल्पान् धरति। पिक्चर टूलबार मध्ये विद्यमानाः इतरे विकल्पाः अनन्तरं विचार्यन्ते। क्लिपबोर्ड द्वारा चित्रयोजनम् अभ्यसामः। लिब्रे आफिस स्प्रेड्शीट् तः अन्यत् स्प्रेड्शीट् प्रति क्लिपबोर्ड मध्ये सङ्गृहीतानां चित्राणां प्रतिकृतिं कर्तुं शक्यते। abc.ods इति नाम्ना नूतनं स्प्रेड्शीट् रचयामः। अयमस्माकम् उद्देशितसञ्चयः। पर्सनल फाइनान्स trackerओड्स् सञ्चिकायाम् एकं चित्रम् इदानीमेव अस्ति। अयमस्माकं सम्पन्मूलसञ्चयः। इदानीं सम्पन्मूलसञ्चयात् यस्य चित्रस्य प्रतिकृतिः करणीया वर्तते तत् चित्रं चिन्वन्तु। चित्रस्य प्रतिकृतिं रचयितुं Ctrl C कीलकद्वयं समानकाले नुदन्तु। इदानीं चित्रं क्लिपबोर्ड मध्ये सङ्गृहीतमस्ति। abc.ods इति उद्देशितसञ्चिकाम् उद्घाटयामः। भवद्भिः सेव् कृतं चित्रं abc.ods मध्ये यत्र संस्थाप्यमस्ति तत् स्थानं चिन्वन्तु। अस्मै सञ्चयाय चित्रं योजयितुं Ctrl V इति कीलकद्वयं नुदन्तु। अस्मदुद्दिष्टसञ्चयं प्रति योजितमस्ति। कैल्क गैलरी तः साक्षात् चित्रयोजनम् अभ्यसामः। गैलरी मध्ये स्प्रेड्शीट् प्रति योजनार्थम् अनेकानि चित्राणि अनेकाः ध्वनयः च वर्तन्ते। तादृशयोजनम् अभ्यसामः। स्टैण्डर्ड् साधनशलाकायां विद्यमानं गैलरी चित्रकं नुदन्तु। तेन सह मेन्युबार मध्ये विद्यमानं टूल्स् विकल्पं नुदन्तु। तत्र गैलरी विकल्पं नुदन्तु। इदानीं गैलरी मध्ये विद्यमानेषु चित्रेषु सञ्चयं प्रति योज्यं चित्रं चिन्वन्तु। गैलरी तः चित्रम् आकर्षयन्तु। स्प्रेड्शीट् मध्ये भवन्तः यत्र इच्छन्ति तत्र संस्थापयन्तु। पर्सनल फाइनान्स trackerओड्स् सञ्चिकायै चित्राणि योजितानि सन्ति। अत्र प्रशिक्षणमिदं समाप्तिमेष्यति। अत्र वयं स्प्रेड्शीट् मध्ये विविधचित्रसञ्चिकानां योजनम् अभ्यसितवन्तः। उदाहरणार्थम् एकस्य सञ्चयस्य क्लिपबोर्ड तः अथवा गैलरी तः चित्राणां योजनम्। अधः विद्यमाने लिंक मध्ये उपलभ्यं चलच्चित्रं पश्यन्तु। एतत् स्पोकेन ट्यूटोरियल् प्रोजेक्ट् इत्यस्य सारांशं वदति। यदि भवतां समीपे उत्तमं बैण्डविड्थ नास्ति तर्हि एतत् अवचित्य पश्यन्तु। स्पोकेन ट्यूटोरियल् टीम पाठमिमम् उपयुज्य कार्यशालां चालयति। ये ऑनलाइन परीक्षायाम् उत्तीर्णतां यान्ति तेभ्यः प्रमाणपत्रमपि दीयते। अधिकविवरणार्थं contact@spoken-tutorial.org इति अणुसङ्केते सम्पृच्यताम्। स्पोकेन ट्यूटोरियल् प्रोजेक्ट् टाल्क् तो a टीचर इति परियोजनायाः भागः अस्ति। इमं प्रकल्पं राष्ट्रियसाक्षरतामिशन् इति संस्था ICT MHRD भारतसर्वकारः इत्यस्य माध्यमेन समर्थितवती अस्ति। अधिकविवरणार्थं spoken-tutorial.org/nmeict-intro इत्यत्र पश्यन्तु। अस्य पाठस्य अनुवादकः प्रज्वलः अपि च प्रवाचकः IIT बाम्बे तः वासुदेवः। धन्यवादः।